सर्वेभ्यो नमो नमः। अयं झुमा बारुई श्री लाल बहादुर शास्त्री राष्ट्रीय विश्वविद्यालयस्य साहित्यविभागस्य शोधछात्रा। अद्य मम उपस्थापन विषयः भोज्यपत्रस्य स्वरूपं वैशिष्ट्यं लेखनोपयोगितां च। सर्वप्रथमे अस्माकं ज्ञातव्यं यत् भोज्यपत्रं किम् अस्ति, किं तस्य स्वरूपम्। प्राचीनकाले भोज्यपत्रं लेखनार्थं प्रयुक्तं प्रसिद्धं माध्यमम् अस्ति। भोज्यवृक्षस्य श्वेतत्वचः निर्मितम् एतत् पत्रं साधनमस्ति। भोज्यवृक्षः मुख्यतः हिमालयप्रदेशस्य वृक्षः। तस्य आङ्ग्लनाम हिमालयन् बर्च, वैज्ञानिकनाम बेटुला यूटिलाइज। प्राचीन हस्तलिखितानि अनेकानि ग्रन्थानि अधुनापि समुपलभ्यन्ते। तानि इतिहासस्य महत्त्वपूर्णं साक्ष्यमस्ति। भोज्यपत्रं भारतीयसंस्कृतेः प्रतीकमस्ति। एतत् ज्ञानसंरक्षणस्य प्राचीनपरम्परां दर्शयति। भारतीयशिक्षायाः अमूल्य ऐतिह्यं च भोज्यपत्रम्। कालिदासेन स्वकाव्ये कुमारसम्भवे वस्त्ररूपेण भोज्यपत्रस्य उपयोगः निर्दिष्टः। भोज्यवृक्षात् श्रेष्ठः दारु लभ्यन्ते। एतद् व्यतिरिक्तः भोज्यदारुभिः ड्रम, सितार, गिटारादीनि वाद्ययन्त्राणि अपि निर्मीयन्ते। भारतीय वन अनुसन्धान केन्द्रस्य देहरादून स्थिताः वैज्ञानिकाः वदन्ति यत् भोज्यपत्रस्य उपयोगः मूर्छारोगोपशमे, रक्तक्षरण निरोधे, विकारशोधनार्थं च प्रयुज्यते। उत्तराखण्ड राज्यस्य गङ्गोत्री मार्गात् 14 किलोमीटर पूर्वं भोजवासा नाम प्रदेशः अस्ति। 2013 वर्षे डेक्कन हेराल्ड पत्रिकायां प्रकाशितवार्तायां निर्दिष्टं यत् पर्यटकाः गङ्गोत्री जलेन सह भोज्यपत्रं शुभम् इति मत्या अपहरन्ति। सेवभोज्यपत्र नामकम् एकम् आन्दोलनमपि आरब्धम्। भोजवासा प्रदेशे कङ्कोट ताराभिः संरक्षितः। स्थानीय संरक्षण अवक्षेण प्रयुज्यते। तत्परं भौगोलिकविस्तारम्। भोज्यवृक्षः मुख्यतः हिमालयस्य उच्चप्रदेशे यथा काश्मीर, हिमाचल, उत्तराखण्ड, नेपाल, भूटानादि स्थानेषु दृश्यते। अधुनापि श्रीनगरस्य, लद्दाखस्य तथा बाल्टिस्तानस्य संग्रहालये भोज्यपत्रे लिखिताः पाण्डुलिपयः सुरक्षितः अस्ति। तत्परं भोज्यपत्रे लिखिताः प्राचीनप्राप्ताः ग्रन्थाः। भोज्यपत्रे लिखिताः प्राचीनप्राप्ताः ग्रन्थाः मध्ये सर्वप्रथमः वोआर् मैनुस्क्रिप्ट्। तस्य भाषा संस्कृतं। कालः पञ्चमी षष्ठी वा शताब्दी। अस्य ग्रन्थस्य विषयः आयुर्वेद चिकित्सा, दैवप्रयागं, मन्त्र उपचाराः च। अस्य ग्रन्थस्य प्राप्तस्थानं कुचा। कुचा वर्तमाने चीन प्रदेशे अवस्थितः। अस्य ग्रन्थः वर्तमाने बोड्लियन लाइब्रेरी यूनिवर्सिटी ऑफ ऑक्सफोर्डे प्राप्तः। तद् व्यतिरिक्तः बक्षाली मैनुस्क्रिप्ट् अपि अस्माकं प्राप्तः। बक्षाली वर्तमाने पाकिस्तान प्रदेशे अवस्थितः। अस्य ग्रन्थस्य प्राप्तस्थानं बोड्लियन लाइब्रेरी यूनिवर्सिटी ऑफ ऑक्सफोर्ड। भोज्यपत्रस्य स्वरूपं दीर्घस्थायित्वं। भोज्यपत्रम् अत्यन्तं सुस्थिरं भवति, अतः शताब्दीनि यावत् न नश्यति। अतः प्राचीनकाले ग्रन्थलेखनार्थम् अत्यन्त उपयोगम् अस्ति भोज्यपत्रम्। तत्परं सौत्कार्यं। भोज्यपत्रं कागजवत् सूक्ष्मं, मृदुं, लघुं च भवति। तत्परं जल निरोधक स्वभावः। भोज्यपत्रे रेजिन् तैलयुक्तस्य उपस्थित्वा जलं सुगमतया न प्रविशति। अतः वर्षासु हिमप्रदेशेषु भोज्यपत्रं सुरक्षितः तिष्ठति। तत्परं धार्मिक सांस्कृतिक महत्त्वं च। प्राचीने मन्त्रलिपिकरणे, तन्त्रग्रन्थेषु, यन्त्ररचनासु च भोज्यपत्रस्य व्यवहारः दृश्यते। औषधीयगुणाः। भोज्यपत्रस्य छालः वातपित्तशमनी, रक्तस्तम्भनी, कर्णरोगनाशिनी च मन्यते। भोज्यपत्राणि उत्तेजकानि इति वर्णितम्।
पर्यावरणीय महत्तम भूस्थिरं धारणाय हिमस्खलन निरोधाय समतलाय च अतीव आवश्यकः। एतद् व्यतिरिक्तं भोज्यपत्रस्य बहुपयोगितं लक्ष्यते। तद् लेखनसामग्री उपकरणनिर्माणम् औषधनिर्माणं भोज्यपत्रेण समुपलभ्यते। तत्परं श्वेतवर्णः भोज्यपत्र हिमाचलप्रदेशस्य प्राप्तः भोज्यपत्र श्वेतवर्णः सूक्ष्मछालः अस्ति। शुभलक्षणताम् अस्य पत्रस्य शुभलक्षणतां मन्यते अतः पर्यटकाः अपि पूर्णरूपेण तद् गृहीतम्। तत्परं भोज्यपत्रस्य लेखनोपयोगिता प्राकृतिकदृढता भोज्यपत्रं दृढं स्थिरम् इति स्वभावेन दीर्घकालपर्यन्तं सुस्थिरं भवति। क्षयरहितं भोज्यपत्रं कागजवत् दीर्घं शीघ्रं न क्षयति न च लुप्यते। लघुभारं भोज्यपत्र अत्यन्त लघुभार हेतु दीर्घयात्रां कर्तुं सुलभम् आसीत्। तत्परं लेखनं सुलभतया पत्रस्य पृष्ठभागः समतलः मृदुः स्वल्पकठोरश्च एतेन लेखन्याः धारणां सुकरं भवति। मत्स्यशोषणक्षमता भोज्यपत्रं मत्स्यः सम्यक् रूपेण शोषयति अतः लिखितं यत् प्रसरति न मलिनं भवति। दीर्घकालपर्यन्तम् अक्षरसंरक्षणं भोज्यपत्रे लिखितानि अक्षराणि सहस्रवर्षपर्यन्तं सुस्पष्टरूपेण तिष्ठति। दाहताप सहनशक्ति भोज्यपत्रं अग्निताप शीततापश्च सहनक्षमता अस्ति। जैविकविशुद्धता एतत् पत्रं पूर्णतया प्राकृतिकं रासायनिकवस्तुना वर्जितम्। एतत् कारणेन भोज्यपत्रम् आध्यात्मिकग्रन्थेषु लिखितः। आकारवैविध्यं लघु मध्यम दीर्घ नानाविधानि आकाररूपाणि भोज्यपत्राणि उपलभ्यानि भवन्ति। पारम्परिकमूल्यवर्ता प्राचीनभारते वेदाः उपनिषदः आयुर्वेदग्रन्थाः बौद्धधार्मिकग्रन्थानि काश्मीरीय साहित्यं च भोज्यपत्रे एव लिखितम्। तत्परं भोज्यपत्रस्य लेखनोपयोगिता तस्य स्थैर्यं लघुभारं प्राकृतिकता अक्षरदीर्घस्थायित्वं दृष्ट्वा प्राचीनकाले एतत् माध्यमं ज्ञानसंरक्षणाय उत्कृष्टः साधनमस्ति। अधुनापि हिमालयस्य उच्चप्रदेशे भोज्यवृक्षः दृश्यते। परन्तु गोमुखं प्रति गच्छन्तः पर्यटकाः जाजावरश्च सततं वृक्षं हानिं कुर्वन्ति। एतत् कार्यं शीघ्रमेव निरसनं कर्तव्यम्। धन्यवादः।